शक्नुवन्ति प्रेक्षकाः अपि वस्तुतः उपरि विद्यमानाः सर्वेपि प्रेक्षकाः अपि संस्कृतप्रेक्षकाः एव पश्यन्तु पूर्णं संस्कृतम् अत्र श्रूयते अहं बेङ्गलूरुनगरे अस्मि अक्षरे अस्मि किं भवत्याः नाम किं भो हरि ओं किं किं प्रेक्षकाः बहु सङ्कोचमनुभवन्तः सन्ति किं किमिति मम नाम विद्वत्सेना इति वदन्ती अस्ति एका प्रेक्षिका सा बहु दूरतः आगतवती इति मन्ये अत्र क्रिकेट् द्रष्टुम् अद्भुत क्रिकेट् मेच् चलति अत्र अहमस्मि अत्र क्षेत्ररक्षकाः किमपि अपि संस्कृतेनैव वदन्तः सन्ति ओ ताडितवान् एव इदानीं कुत्र पतितमिति न ज्ञायते धावनम् एकधावनं तु कृतवान् द्वितीयधावनार्थम् इदानीं गच्छन् अस्ति ताडितवान् परन्तु औट् न अभवत् अद्भुतक्रीडा चलन्ती अस्ति अत्र अद्भुतम्